ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। सर्वेभ्यो नमो नमः। वयं संस्कृत भाषायां प्रवचनं शृणुमः। अहं वक्ता, भवन्तः सर्वे श्रोतारः सन्ति। अद्यतनस्य प्रवचन विषयः उपनयन संस्कार माहात्म्यम्। किमर्थम् अस्माकं जीवने उपनयन संस्कारम् आवश्यकमस्ति। अस्माकं पूर्वजाः ऋषयः बहु दूरदृष्ट्या स्व अनुभवपूर्वकेन स्वीय रचनानि वेदानुकूलपूर्वकेन कृतवन्तः। ते सर्वे अपि तेषु ग्रन्थेषु पारस्करगृह्यसूत्राणि सूत्रशास्त्राणि एवं बहूनि स्मृतिग्रन्थानि सन्ति। श्रुति आधारेण अस्माकं पूर्वजाः ऋषयः स्मृतिग्रन्थानि रचितानि तैः। अतः वयं मानवाः अस्मिन् काले, अस्मिन् आधुनिककाले कथं आरोग्यपूर्वकेन आनन्दपूर्वकेन सन्तुष्टकर जीवन तदर्थं कथं जीवनयापनं कुर्मः तदर्थं ते उक्तवन्तः। स्वशास्त्रेषु आदिष्टवन्तः, आज्ञां दत्तवन्तः। 16 संस्काराः सन्ति। मानवस्य जन्मतः आरभ्य मरणपर्यन्तं 16 संस्काराः सन्ति। गर्भधान संस्कारं, तदनन्तरं अन्त्येष्टि संस्कारम्। अस्मिन् मध्ये सम्पूर्णं मिलित्वा 16 संस्काराः सन्ति। अस्मासु एतेषु संस्कारेषु एकः संस्कारः अस्ति उपनयन संस्कारः। प्रारम्भे जन्मसमये प्रथमजन्म माता ददाति, अनन्तरं द्वितीयजन्म अपि भवति। प्रथमजन्मसमये अस्माकं परिचयः भूगोलविषये भवति। वयं सर्वे भूगोलं पश्यामः, विश्वं पश्यामः, सर्वाणि पदार्थानि पश्यामः। किन्तु तदनन्तरं यदा वयं अष्टमवर्षे, नवमवर्षे, एकादश, षोडश विवाह समय तावत् पर्यन्तं वयं सर्वे गुरुतः ज्येष्ठतः विद्यां गृह्णीमः। यदा वयं विद्या ज्ञानार्थं प्रयत्नं कुर्मः तदा द्विजन्म प्राप्नुमः। द्विजन्मार्थं द्विजन्म समये एव तदर्थं वयं प्रयत्नं कुर्मः। अस्मिन् समाजे संसारे अस्माकं गौरवं भवति, अस्माकं यशः कीर्तिर्भवति ज्ञान संपादन अनन्तरमेव। तदर्थम् अवश्यरूपेण सर्वैः उपनयन संस्काराः करणीयः अस्ति। उपनयन संस्कारे तस्य आयुः अस्ति
गर्भाष्टमे इत्युक्ते अष्टम वर्ष अनन्तरं सम्पूर्णं कृत्वा अथवा एकादश द्वादश षोडश अथवा पञ्चविंशति वयः समये अवश्यमेव उपनयन संस्कारः करणीयः अस्ति। तदनन्तरमेव गृहस्थाश्रमे प्रवेशार्थम् अधिकारं लभते, नो चेत् न लभते। उपनयन संस्कार विषये शास्त्रः किं वदति, ऋषयः किं वदन्ति? एकं मन्त्रमस्ति, भवन्तः सर्वे जानन्ति, यज्ञोपवीत मन्त्रं। यज्ञोपवीत मन्त्रं पारस्कर गृह्यसूत्र ग्रन्थेषु गृहीतः। अस्य मन्त्रस्य अर्थमपि वयं जानीमः। वयं गृहस्थिनः स्वपुत्रान् स्वसन्तानार्थं तस्य शारीरिक मानसिक उन्नत्यर्थम् आत्मिक उन्नत्यर्थम् अवश्यरूपेण गुरोः समीपं गुरुकुलम् अवश्यरूपेण तत्र वयं प्रेषयामः, तत्र नयामः। तत्रैव गुरुकुले स्थित्वा 25 वयः पर्यन्तं सः सर्वाणि शास्त्राणि यदि सः पठति चेत् सः सम्पूर्ण विद्वान् भवति। तेन विश्वे समाजे संसारे तस्य कीर्तिर्भवति, वेदप्रचारं भवति। तदर्थं वयं प्रयत्नपूर्वकेन अस्माकं सन्तानस्य उपनयन संस्कारम् अवश्यं करणीयमस्ति। यदि अस्य मन्त्रस्य यज्ञोपवीत मन्त्रस्य यदि वयम् अर्थं जानीमः चेत् सम्यक् भवति। एवमेव उपनयनम् अस्य अर्थमपि किमस्ति? नयं, नयनम् इत्युक्ते नयति इति नयनं। नयति वयं मया सह अस्माभिः सन्तानं गृहीत्वा गुरुम् आश्रयं प्रेषयित्वा दत्वा अनन्तरं वयं गृहम् आगच्छामः। तत्रैव स्थित्वा सः गुरोः पार्श्वे स्थित्वा गुरोः सन्निधौ स्थित्वा सर्वा विद्याः सः पठति। तदर्थं नयनं भवति। उपनयनम् इत्युक्ते गुरोः समीपे तिष्ठति। तदर्थं सूत्रं धारणम् आवश्यकमस्ति। तस्य सूत्रधारणविषये एकं मन्त्रं वयं पठामः। सः मन्त्रः ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतमसि यज्ञस्य त्वा यज्ञोपवीतेन उपनह्यामि। एवं सः मन्त्रं पठित्वा धरति, गुरोः धारयति। एवं अस्य मन्त्रस्य वयम् अर्थं जानीमः। यज्ञोपवीतं परमं पवित्रं। यज्ञोपवीतं नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनमस्ति। यज्ञस्य उपवीतं यज्ञोपवीतं। यज्ञः पञ्चयज्ञाः सन्ति। ब्रह्मयज्ञः, देवयज्ञः, पितृयज्ञः, अतिथियज्ञः, बलिवैश्यदेवयज्ञः। तदर्थम् उपवीतं, तदर्थम् अस्माकं कृते प्रेरणादायकं भवति। एतत् सूत्रं, तं सूत्रं वयं धारयामः, तत् सूत्रं वयं धारयामः। तत् सूत्रस्य नाम यज्ञोपवीतमस्ति। तस्मिन् सूत्रे तिस्रः तन्तवः सन्ति। एकस्य तन्तु तस्य अर्थं किमस्ति? पितृऋणमस्ति, द्वितीयस्य देवऋणमस्ति, तृतीयस्य ऋषिऋणमस्ति। पितृऋणं पितरो माता पित्रोः सेवा यदि वयं कुर्मः, सेवां कुर्मः, तदा तस्य ऋणस्य विमुक्तिर्भवति। अनन्तरं देवयज्ञं भवति, देवऋणं भवति। पञ्चभूतानां अस्माकं शरीरः पञ्चभूतादेव आगतः। तदर्थं पञ्चभूतानां शुद्ध्यर्थं, पवित्रार्थं, तस्य शुद्धीकरणार्थं वयं प्रतिनित्यं
देवयज्ञं कुर्मः चेत् अग्निहोत्रं कुर्मः चेत् पञ्चभूतानां शुद्धिर्भवति शक्तिर्भवति तेन तैः पञ्चभूतैः अस्माकं जीवनयापनं भवति तदर्थं वयं प्रतिनित्यं देवयज्ञं कुर्मः अग्निहोत्रं कुर्मः चेत् सम्यक् भवति अस्माकं कृते आरोग्यदायकं भवति अनेन एव अग्निहोत्रपूर्वकेन यदि वयं कुर्मः चेत् ऋणविमुक्तिर्भवति देवऋणविमुक्तिर्भवति तृतीय तन्तु तस्य अर्थः किमस्ति ऋषिऋणम् अस्माकं पूर्वजाः ऋषयः बहूनि शास्त्राणि दत्तानि ते सर्वे दत्तवन्तः ते सर्वेपि स्वीय अनुभवपूर्वकेन वेदानुकूलपूर्वकेन परमेश्वर तस्य प्रेरणया ते स्वस्वशास्त्रं निर्मितवन्तः तेषु शास्त्रेषु बहु सत्यविद्याः सन्ति तस्य शास्त्रस्य अध्ययनं कृत्वा यदि वयं स्वपुत्रं पुत्रीम् अथवा शिष्यं पाठयामः तेन ऋषिऋणं तस्य विमुक्तिर्भवति अतः त्रीणि ऋणानि सन्ति तदर्थं वयं प्रयत्नं कुर्मः तदर्थं यज्ञोपवीतधारणं कुर्मः यज्ञस्य उपवीतं भवति यज्ञस्य उपवीतं यज्ञस्य अधिकारं ददाति अतः तस्य सूत्रस्य नाम यज्ञोपवीतम् अस्ति यज्ञोपवीतं कथमस्ति यज्ञोपवीतं परमं पवित्रम् एतत् सूत्रं परमं पवित्रम् अस्ति परमं पवित्रं किमर्थम् अस्ति भगवतः आज्ञा अस्ति भगवतः आज्ञा अस्ति आदेशः अस्ति तदर्थम् एषः सूत्रः परमपवित्ररूपकेन वयं पश्यामः चेत् सम्यक् भवति परमपवित्रः कोऽस्ति परमेश्वरः एव अस्ति परमेश्वर प्राप्त्यर्थम् एतत् सूत्रम् अस्माकं कृते उपयोगकरं भवति तदर्थम् अस्य सूत्रस्य नाम परमपवित्रम् अस्ति परमेश्वर प्राप्त्यर्थम् ईश्वर साक्षात्कारार्थं मोक्ष प्राप्त्यर्थम् एतत् सूत्रम् अस्माकं कृते उपयोगकरं भवति तदर्थम् अस्य सूत्रस्य विशेषणमस्ति परमपवित्रम् यज्ञोपवीतं परमं पवित्रं प्रजापतेः यत् सहजं पुरस्तात् प्रजापतेः यत् सहजं पुरस्तात् प्रजापति अस्ति अस्माकं प्रजापति अस्ति प्रजापतेः परमपवित्रम् अस्ति प्रजापति को अस्ति अस्माकं शाश्वत पिता अस्ति परमेश्वरः तस्य नाम प्रजापति प्रजापतेः षष्ठी विभक्ति एकवचनम् अस्ति प्रजापति सः अस्माकं मातृगर्भे यत् सहजं पुरस्तात् सहजतया पूर्वमेव तस्य नाडीरूपेण तत्र यज्ञोपवीत संस्कारं कृतवान् परमेश्वरः प्रजापति तदेव प्रथम जन्म अस्ति मातृगर्भे वयं तत्र स्थित्वा अस्माकं शरीरस्य निर्माणं भवति अवयवानां निर्माणं भवति कथं भवति माता यत् खादति माता यस्य फलस्य रसं पिबति तेन अस्माकं निर्माणं भवति तदर्थं माता निर्माता भवति इति सर्वे वदन्ति शास्त्रे अपि अस्ति सर्वे ऋषयाः वदन्ति माता निर्माता भवति अतः माता जागरूकतया गर्भावस्था विषये तस्मिन् समये जागरूकतया भोजनादि पदार्थानि सः आयुर्वेदानुसारेण यदि गृह्णाति तदा सम्यक् भवति व्यवहारमपि विचारमपि आलोचना मानसिक विचारमपि एवमेव भवेत् वेदानुकूलं भवेत् तेन एव तस्य गर्भस्थ शिशोः निर्माणं सम्यक् भवति शारीरिक निर्माणं मानसिक निर्माणं सम्यक् भवति बौद्धिक निर्माणमपि सम्यक् भवति अतः माता सम्यक् रूपेण निर्माणार्थं गर्भस्थ शिशोः निर्माणार्थं तस्य जागरूकता सावधानता आवश्यकता अस्ति अस्तु अतः प्रजापते परमपिता परमेश्वरः तस्मिन् गर्भे अस्माकं पूर्वमेव सहजतया यज्ञोपवीत संस्कारं कृतवान् तद् नाडी अस्ति ब्रह्ममुडी अस्ति तदेव वयं जानीमः सर्वत्र प्रत्यक्षरूपेण सर्वे जानन्ति एव
अतः प्रजापतेः यत् सहजं पुरस्तात् एतत् सूत्रं कथमस्ति? प्रजापते यत् सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रम्। एतत् सूत्रम् आयुष्यम्, अस्माकम् आयुः वर्धनं भवति। अनेन सूत्रधारणेन यदि वयं योगसाधनां कुर्मः, व्यायामादिकं कुर्मः, एवमेव प्रकृति अनुसारेण आयुर्वेदानुसारेण यदि वयं भोजनादिकं कुर्मः चेत् अस्माकम् आयुः वर्धते। तदर्थम् एतत् सूत्रं प्रेरयति। अतः अस्य सूत्रस्य आयुष्यं विशेषणमस्ति। आयुष्यवर्धनार्थम् एतत् सूत्रं धारणम् आवश्यकमस्ति। वामभुजतः दक्षिणभुज नीचैः पर्यन्तं वयं धारयामः। अतः हृदयतः तस्य धारणं भवति, घर्षणं भवति। अनेन घर्षणेन तरङ्गरूपेण अस्माकं हृदयमपि दृढं भवति। अतः अवश्यरूपेण सर्वैः कुलमतवर्गविभेदं सर्वं विस्मृत्य सर्वैः धारणीयम् अस्ति एतत् सूत्रम्। एतस्य सूत्रस्य धारणविषये कुलप्रातिपदिकं न भवति, मतप्रातिपदिकं न भवति। सर्वे अपि यथोचितरूपेण सर्वे धारयेयुः इति वेदं वदति, शास्त्रं वदति। अतः आयुष्यम् अग्र्यं भवति। अनेन सूत्रधारणेन अस्माकं जीवनम् उन्नतिं भवति। तदर्थम् अग्रेसरं भवति। शारीरिकरूपेण, मानसिकरूपेण, बौद्धिकरूपेण, आत्मोन्नतिकरूपेण सर्वे अपि प्रयत्नं कुर्युः इति एतत् सूत्रं प्रेरयति, सन्देशं ददाति, आदेशं ददाति, आज्ञां ददाति, अस्माकं कृते स्मृत्यर्थं भवति। अतः आयुष्यम् अग्र्यमपि भवति। अतः सर्वे अपि अत्र महिला प्रसक्ति न भवति, पुरुष प्रसक्ति न भवति। सर्वे अपि समानतया अस्य सूत्रधारणम् आवश्यकम् इति शास्त्रं वदति। आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं, सर्वान् रोगान् दूरं करोति, शुद्धं भवति। सर्वान् रोगान् दूरं करोति, अस्माकं कृते आरोग्यदायकं भवति। अतः प्रतिमुञ्च सर्वान् दुष्टसंस्कारान् दूरं करोति। मुञ्च इत्युक्ते दूरं कृत्वा अस्मान् रक्षयति। अतः प्रतिमुञ्च शुभ्रं, शुचि शुभ्रता पवित्ररूपेण अस्य रक्षणम् अवश्यमेव करणीयमस्ति। अतः आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं, यज्ञोपवीतं बलम् अस्तु तेजः। यज्ञोपवीतम् अस्माकं कृते बलदायकं भवति, यज्ञोपवीतम् अस्माकं कृते ऊर्जदायकं भवति, तेजोदायकं भवति। अतः अवश्यरूपेण वयं सर्वे अस्माकं सन्तानस्य यज्ञोपवीतसंस्कारम्, उपनयनसंस्कारं करणीयमस्ति। एवमेव आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं, यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतमसि यज्ञस्य त्वा यज्ञोपवीतेन उपनह्यामि। अहम् अद्य यज्ञोपवीतसंस्कारेण, उपनयनसंस्कारेण उपनह्यामि, बन्धकं भवामि। यतोहि अहं ब्रह्मचारी अस्मि। ब्रह्मणि चरति इति ब्रह्मचारी। वेदविद्यार्थं, शास्त्र अध्ययनार्थम् अहं गुरोः पार्श्वे बन्धनं, तस्य सन्निधौ तत्रैव तिष्ठामि, वेदविद्यां सम्पूर्णं करोमि। तदर्थमेव अहम् उपनह्यामि, एतत् सूत्रं धारयामि इति सर्वे अस्माकं समक्षे उपविष्टवन्तः। ते तस्मिन् समक्षे सर्वासु प्रजासु समक्षे सः अधिकारिकपूर्वकेन सा वटु ब्रह्मचारी उपनयनं यज्ञोपवीतं धारयति। तदर्थं सा वदति, अहम् अद्य यज्ञं कर्तुं वेदविद्यां पठितुम् अधिकारं प्राप्नोमि। तदर्थं भवन्तः सर्वे आशीर्वादं ददतु इति सा वदति। अतः अस्माकं कर्तव्यमस्ति प्रयत्नपूर्वकेन अस्माकं सन्तानस्य उपनयनसंस्कारं गुरोः मुखतः, गुरोः सम्मुखे सन्निधौ अवश्यमेव स्वगृहे अथवा गुरुकुले अवश्यरूपेण करणीयमस्ति।
तदनन्तरं वेदारंभ संस्कारः भवति। वेदारंभ संस्कारम् इत्युक्ते वेदस्य पठनपाठनम् अध्ययनम् अध्यापनं तस्य प्रारम्भो भवति, अतः वेदारंभ संस्कारः अपि भवति। अतः भवन्तः सर्वे एतत् वचनं ऋषेः वचनमस्ति। यज्ञोपवीत संस्कारम् अस्माकं जीवने बहु अमूल्यमस्ति, बहुमूल्यमस्ति। तदर्थं भवन्तः सर्वे अपि प्रयत्नं कुर्वन्तु, सर्वान् प्रेरयतु। उपनयन संस्कारार्थं वयं सर्वे विवाह संस्कारे अपि पश्यामः, तत्र विवाहात् पूर्वम् उपनयन संस्कारं कुर्वन्ति। वधू वर तयोः अपि उपनयन संस्कारम् अवश्यमेव करणीयमस्ति इति शास्त्रम् आदिशति। अतः भवन्तः सर्वे अपि एवमेव प्रयत्नं कृत्वा उपनयन संस्कार प्रचारार्थं सर्वेषां कृते ज्ञानार्थं, विज्ञापनार्थं, अवगमनार्थं भवन्तः सर्वे प्रयत्नं कुर्वन्तीति मम आकांक्षा अस्ति, मम प्रार्थना अस्ति। अतः एव अद्य अहम् उपनयन संस्कार माहात्म्यम् इति विषयं गृहीतवान्। तदर्थमेव अहं संस्कृतभाषायां प्रवचनं करोमि। संस्कृतभाषा तदनन्तरमेव तस्य ज्ञानं, तस्य पठनम् अध्ययनं प्रारम्भं भवति। अतः अवश्यरूपेण संस्कृतस्य अभ्यासम् अस्माकं कृते बहु अमूल्यमस्ति। तदर्थं भवन्तः सर्वे प्रयत्नं कुर्वन्ति। तदर्थं भवतां कृते मम साधुवादः अस्ति। एवमेव प्रतिनित्यं भवन्तः सर्वे संस्कृत संभाषणार्थं प्रयत्नं कुर्वन्तु। यतोहि अस्माकं जीवने बहूनि शब्दानि पदानि संस्कृत शब्दानि सन्ति। वेदेषु, शास्त्रेषु, ऋषिकृत ग्रन्थेषु सर्वा विद्या संस्कृत वाङ्मये अस्ति, साहित्ये अस्ति। तदर्थं वयं सर्वे प्रयत्नपूर्वकेन संस्कृतं पठामः चेत् तस्य अर्थं जानीमः। वयं प्रतिनित्यं संध्यावन्दनं कुर्मः, वयं प्रतिनित्यं यज्ञादिकं कुर्मः, वयं प्रतिनित्यं भगवद्गीता श्लोकानि पठामः, मंत्राणि पठामः, सूत्राणि पठामः। यदि वयं संस्कृतं जानीमः चेत् तस्य सूत्रस्य अर्थं पठनतः एव अस्माकं मनः तस्य भावम् आगच्छति। तदर्थं प्रयत्नपूर्वकेन संस्कृतम् आवश्यकमस्ति। यदि वयं संस्कृतं पठामः, अभ्यासं कुर्मः चेत् अस्माकं आत्मनः संतृप्त्यर्थं भवति, परलोक सिद्ध्यर्थम अपि भवति, मोक्षार्थं भवति, ईश्वर साक्षात्कारार्थं भवति। यतोहि एषा भाषा परमात्मा भाषा अस्ति, आत्मभाषा अस्ति। तदर्थं वयं सर्वे प्रयत्नं कुर्मः। एवमेव निरन्तरम् अस्माकं प्रयत्नं एवमेव भवेत्, प्रसारणं भवेत्, प्रचारं भवेत्। यदि अस्माकं जीवने भगवतः आशीः कृपा दृष्टिर्भवति चेत् तावत् पर्यन्तं वयं सर्वे एवमेव संस्कृतभाषा प्रचारार्थं, संस्कृतभाषा अभ्यासार्थं निरन्तरं प्रयत्नं कुर्मः। अस्तु, भवन्तः सर्वे श्रद्धया भक्त्या अस्य प्रवचनं श्रुतवन्तः, तदर्थं साधुवादः। भगवता आशीः संस्कृत रक्षणार्थं, वेद रक्षणार्थं भवन्तः सर्वे स्व समयं प्रददाति। एवमेव आत्मोन्नति अर्थं भवन्तः सर्वे आकांक्षा मम आशीः ददामि, एवं प्रयत्नं करोमि। भवन्तः सर्वे एवमेव श्रद्धां प्रकटवन्तु। स्वस्तिर्भवतु, शुभं भवतु। ओम शान्ति।